ओम मुनित्रय नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः किं किं पठितं तदेकवारं स्मरामः। वयं तावत् द्वन्द्वप्रकरणे स्मः। द्वन्द्वसमासप्रकरणे द्वन्द्वसमासप्रकरणस्य तत्र पञ्चदशः पाठः गतः पाठः आसीत्। तस्मिन् पाठे आनङ्कृतो द्वन्द्वे इति सूत्रस्थः विशिष्टः विचारः कृतः। योनिसम्बन्धवाचकानां शब्दानां द्वन्द्वे सत्यपि आननः व्यवस्था दृष्टा। किञ्च तत्र सूत्रगतं तत्र विशिष्टं विचारमादाय अपि चिन्तनं कृतं। नाम पुत्रशब्दे परतः अपि तत्र पितापुत्रौ इति रूपसिद्धिः कृता। तातपुत्रौ इति तु न भवति, रुदन्तादेव परे पुत्रशब्दः अपेक्षितः भवति। अतः पितामहाः इत्यत्रापि पितृपितामहाः इत्यत्रापि ऋकारान्तस्य तत्र एकवद्भावः आनङ्गादेशः न भवति। ततः परमस्माभिः सूत्रं पठितम् आनङ्गविधायकमेव देवताद्वन्द्वे च। तस्य मित्रावरुणौ इत्यादीनि उदाहरणानि दृष्टानि। ततः परं तत्रैव वार्तिकमेकं पठितं। वायुशब्दप्रयोगे प्रतिषेधः, आनङः प्रतिषेधः वायुशब्दप्रयोगसन्दर्भेन कार्यः। अग्निवायु वायुवग्नि इति उदाहरणं दृष्टम्। उभयत्रापि नाम देवताद्वन्द्वे च इत्यत्र अपि च आनङ्कृतो द्वन्द्वे इत्यत्र च तत्र आनङ्कृतो द्वन्द्वे इत्यत्र ऋतः इत्यनुवर्तमाने पुनः ऋतः इति पदग्रहणं कुतः अत्रापि आनङ्कृतो द्वन्द्वे इत्यतः द्वन्द्वे इत्यस्य अनुवर्तमाने पुनः अत्र द्वन्द्वे इति पदग्रहणं कुतः इति अपि अस्माभिः तत्र सिद्धान्तपूर्वकं विचारितम्। ततः परम् ईदग्नेः सोमवरुणयोः इति सूत्रं ततश्च तत्सूत्रान्तर्गतत्वेन षत्वापेक्षां पूरयितुम् अग्नेः स्तुतसोमाः इति षत्वविधायकं सूत्रमपि अस्माभिः पठितम्। एतावत् पर्यन्तं वयं गतपाठे पठितवन्तः। इदानीं वयम् अग्रे पठामः। अग्रिमं सूत्रं वर्तते इद्वृद्धौ इति। सूत्रे इत् इति एकं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं तत्। वृद्धौ इति तत्र सप्तमी विभक्तेः एकवचनं भवति। वृद्धि इति इकारान्तस्य शब्दस्य। तत्र ईदग्नेः सोमवरुणयोः इत्यतः अग्नेः इति अनुवर्तते। अपि च देवताद्वन्द्वे च इत्यतः देवताद्वन्द्वे इत्यनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु अस्ति एव। कथयति अतः एव व्याख्याता अग्नेरिति देवताद्वन्द्वे इति च अनुवर्तते। अनयोः द्वयोः अनुवर्तनं भवति इति अग्रे कथ्यते।
वृद्धिशब्देन वृद्धिमल्लक्ष्यते। वृद्धिमत् लक्ष्यते इत्यर्थः। वृद्धिः अस्य अस्ति अथवा वृद्धिः अस्मिन् अस्ति इति लक्ष्यते। तत्र वृद्धिवर्णविशेषः न लभ्यते आ ऐ औ इति, परन्तु सः वृद्धिवर्णः यस्मिन् अस्ति तत् वृद्धिमत् लभ्य अत्र लक्षितः भवति। कुतः इत्येतत् कथयति अग्रे। देवताद्वन्द्वे केवलवृद्धिरूपोत्तरपदासम्भवात् इति। नाम देवताद्वन्द्वः यदि वक्तव्यः अथवा कर्तव्यः तर्हि देवताद्वन्द्वे सति केवला या वृद्धिः वर्तते सा वृद्धिः तत्र उत्तरपदत्वेन कदापि क्वापि कस्मिन्नपि उदाहरणेन लभ्यते। आ ऐ औ इति खलु वृद्धिः। अतः तादृशदेवतावाचकः शब्दः यः कोऽपि न यत्र एषः आ अथवा ऐ अथवा औ इति वर्णः उत्तरपदत्वेन देवताद्वन्द्वे लभ्येत। अतः एतादृश व्याख्यानबलादेव अत्र वृद्धिशब्देन वृद्धिमत् तत्र यत्पदं भवति तत्पदं लक्ष्यते, तत्पदमत्र ज्ञायते, तस्य च अत्र ग्रहणं कर्तव्यम्। तदाह अतः आह किम् आह सूत्रार्थं वृद्धिमदिति तत्र मूले पश्यन्तु। वृद्धिमति उत्तरपदे नाम वृद्धिमत् यत् उत्तरपदम् अस्ति तस्मिन् परतः सप्तमी विभक्तेः एकवचनमस्ति वृद्धिमति। वृद्धौ इति सप्तम्यन्तात् सः अर्थः लब्धः। वृद्धिमति उत्तरपदे अग्नेः इदादेशः स्यात्। अग्निशब्दः यः वर्तते तस्य इत् इति आदेशः भवति खलु। इति सूत्रार्थः। अपि च देवताद्वन्द्वे एव अयम् इतादेशः। अग्निः एकः देवः भवति, देवता एका भवति इति वयं जानीमः। अतः तस्य इकारस्य स्थाने इकारादेशः भवति इति। जिज्ञासा स्यात् आदौ एव इकारः अस्ति, पुनः कुतः इकारादेशः, तस्याः जिज्ञासायाः तु समाधानम् अचिरेण भविष्यति। भवतु। तर्हि किम् उक्तवान्? इति सूत्रार्थः उक्तः। ततः अग्रे किं कथयति? इदिति तकारः उच्चारणार्थः इति। नाम इति इत्यत्र यः तकारः उक्तः सः उच्चारणार्थः एव केवलम्। प्रयोजनाभावान् नेत्संज्ञा, तस्य इति संज्ञा अस्ति इति न मन्तव्यम्। कुतः? प्रयोजनं नास्ति, यत्किमपि प्रयोजनं नास्ति तस्य। अतः उच्चारणसौकर्याय एव सः तकारः प्रयुक्तः। अग्रे कथयति नापि तप्रकरणं तपरस्तत्कालस्य इति व्यवस्थार्थमपि यत्र तकारः न पठितः। कुतः? अग्रे कथयति विधीयमानत्वादेव सवर्णाग्राहकत्वात् इति। अणुदितसवर्णस्य चाप्रत्ययः एवं खलु। अतः तत्र अविधीयमानः अण् इत्युच्यते। अत्र तु एषः अण् विधीयमानः वर्तते। अविधीयमानः अण् उदिच्च सवर्णस्य संज्ञा स्यात्, सवर्णस्य बोधकः स्यात् इति खलु तत्र उच्यते। परन्तु एतस्य इकारस्य अविधीयमानत्वं नास्ति, विधीयमानत्वं वर्तते। इति वृद्धौ इति सूत्रेण विधीयमानत्वम् अस्य साक्षात् दृश्यते। अतः तत्र तप्रकरणस्य नाम सः तत्र समकालिकान् अथवा अन्य कालिकानाम् अपि ग्रहणं करिष्यति। अयम् इकारः दीर्घस्यापि अथवा प्लुतस्यापि ग्रहणं करिष्यति इति न शङ्कनीयम्। कुतः? यतः अविधीयमानः अण् एव तथा गृह्णाति, विधीयमानः अण् तु स्वसवर्णं न गृह्णाति। अतः प्रकृते तत्र तपरस्तत्कालस्य इति व्यवस्थार्थमपि तकारः न पठितः वर्तते। अपि तु एष तकारः तत्र
उच्चारणार्थ एव अस्ति, उच्चारणसौकर्यार्थ एव अस्ति। तत्र च ऋषिः स्वतन्त्रः भवतु। अग्रे उदाहरणे प्रविशामः। अग्नामरुतौ इति उपरि कथयति मूले किम्? अग्नामरुतौ देवते अस्य आग्निमारुतं कर्म। समीचीनम् खलु? अग्नामरुतौ यस्य कर्मणः देवते वर्तेते, यस्य यज्ञकर्मणः वा यागकर्मणः वा अथवा यस्य कस्यापि कर्मणः, तादृशं कर्म यस्य इमे एते द्वे देवते स्तः, इमे द्वे देवते स्तः, तत्कर्म आग्निमारुतं कर्म भवति। समीचीनम्। तत्र अग्नामरुतौ इत्यत्र तु आनङ् श्रूयते भवति च। कथं कुतः? यथा अग्रे मरुतिति उत्तरपदं यद् वर्तते तद् वृद्धिमत् नास्ति। वृद्धिमति सति एव तत्र अग्नि इत्यस्य इकारस्य इत्वम् अग्रे करिष्यते। किमर्थं च करिष्यते इत्यपि स्पष्टी भविष्यति। परन्तु उदाहरणे अग्नामरुतौ इति यत् पठितं तत्र पश्यन्तु, अग्निश्च मरुच्चेति विग्रहः क्रियते। समीचीनं। तत्र देवताद्वन्द्वे च इत्यनेन आनङ् भवति। अग्निशब्दस्य यः इकारः अस्ति तस्य स्थाने आनङ् भवति। समीचीनम्। ततः अग्नामरुत् इत्यस्मात् शब्दात् कथयति अग्रे आग्निमारुतं कर्म इति। आग्निमारुतम् इत्यस्य प्रयोगस्य सिद्धिः भवति। कथं भवति चेत् सास्य देवता इत्यस्मिन् अर्थे अस्माभिः अग्रे पठिष्यते। सास्य देवता इत्यनेन सूत्रेण तत्र अण् विधीयते। समीचीनं। नाम यः तत्र अस्ति मूलशब्दः अग्निमरुत्, अग्नामरुत् इति मूलशब्दात् सास्य देवता इत्यस्मिन् अर्थे, नाम सा अस्य देवता अस्ति इति तद्धितेषु पठिष्यते। अतः अग्निमरुते अग्निमरुतौ देवते यस्य इत्यस्मिन् अर्थे अण् प्रत्ययः। का स्थितिः जायते? अग्नामरुत्, अग्निमरुत् इति न वक्तव्यम्, अग्नामरुत् अण् इत्यवस्थायां तत्र कथयति अग्रे तद्धितान्त प्रातिपदिकावयवत्वात् सुपोलुक्। लौकिक विग्रह तद्धितेषु अपि भवति, अलौकिकोऽपि भवति। कथम्? अग्नामरुते अग्नामरुतौ देवते यस्य इति लौकिक विग्रहः। अलौकिक विग्रहः अग्नामरुत् औ अण् इति अलौकिक विग्रह। अलौकिक विग्रहावस्थायामत्र तद्धितान्त प्रातिपदिकावयवत्वात्, अतः कृत्तद्धित समासाश्च इत्यनेन इदानीं प्रातिपदिक संज्ञा कस्य? अग्नामरुत् औ अण् इति एतावतः समुदायस्य तद्धितान्तत्वात् प्रातिपदिक संज्ञा। प्रातिपदिके सति सुपोधातु प्रातिपदिकयोः इत्यनेन लुक्। समीचीनम्। अतः अग्नामरुत् इति अवशिष्यते। समीचीनम्। तत्र कथयति अग्निवारुणम् अग्रे किमुक्तम्? अग्निवरुणौ इति तत् अग्रिमम् उदाहरणं ददाति। अग्निवरुणौ देवते यस्य। अत्रैव पश्यन्तु, प्रथमे उदाहरणे एव तत्र अणि सति तत्र उभयपदवृद्धिः भवति। अनुशतिकादीनाञ्च नैव उभयपदवृद्धिविधायकं सूत्रम् अग्रे वक्ष्यते। केन? देवताद्वन्द्वे च इत्यपि एकं सूत्रम्, अन्यत् सूत्रं। देवताद्वन्द्वे च इति एकमेव सूत्रं नास्ति, अन्यदपि एकं सूत्रं वर्तते। तच्च सप्तमाध्यायस्य तत्र तृतीयपादे एकविंशं सूत्रं भवति। अधुनैव अस्माभिः सद्यः एव पूर्वं यद् देवताद्वन्द्वे च इति सूत्रं पठितम्,
तत्तु षष्ठाध्यायस्य तृतीयपादस्य वर्तते। तद् आनङ्विधायकं प्रकृते अग्नामरुत इत्यत्र अणिपरतः उभयपदवृद्धिविधायकं सूत्रं देवताद्वन्द्वे च मूले अत्रापि वक्ष्यते, विशेषेण तु अग्रे पठिष्यते। अतः तेन उभयपदवृद्धिः भवति। अग्ना इत्यत्र विद्यमानस्य अकारस्य अपि आ इति वृद्धिः भवति, मरुत् इत्यत्र विद्यमानस्य आ इति वर्णस्यापि तत्र वृद्धिः भवति खलु। अतः अग्नामारुत इति लभ्यते। अग्नामारुत इत्यवस्थायाम् इदानीं तत्र अग्निशब्दः यः वर्तते, तत्र अग्निशब्दस्य यः इकारः वर्तते तस्य इकारविधानमेव क्रियते। वस्तुतः अग्रे पठिष्यते अस्माभिः। देवताद्वन्द्वे च इत्यनेन प्राप्तः यः अत्र आनङ्, तम् आनङं प्रबाध्य इकारः अत्र विधीयते। सद्यः बुद्धौ इदं स्थापयन्तु। अग्नामारुतम् इत्यत्र यः आकारः तस्य इत् विधानं क्रियते। केन? इद् वृद्धौ इत्यनेन। कुतः? वृद्धिमत्पदम् अग्रे अस्ति। तत् किं वर्तते? मारुतम्। तत्र अस्माभिः उभयपदवृद्धिद्वारा तत्रापि वृद्धिः प्राप्ता इति चेत् वृद्धिमत्वं मारुत इति शब्दे वर्तते। अतः तत्र अग्ना इत्यत्र आ यः अस्ति तस्य स्थाने इ इति भवति। अतः आग्निमारुतम् इति तत्र प्रयोगः भवति। यत्र तु वृद्धेः प्रसङ्गः नास्ति तत्र तु अयमानङ् भवत्येव। तत्र अग्नामरुतौ इत्येव। यत्र वृद्धिमत्पदं परतः लभ्यते तत्र देवतावाचिनः शब्दस्य तत्र इत्वं भवति। आग्निमारुतम् इति भवति इति काचित् स्पष्टता इत्वविधानस्य, अग्निशब्दस्य इत्वविधानस्य अधुना जाता। अन्या स्पष्टता अग्रे भविष्यति। समीचीनम्। अग्रे कथयति। अग्निवर्णौ इति अग्रिमम् उदाहरणं प्रस्तौति। ईदग्नेः इति त्वं प्रकृते अग्निवर्णौ देवते अस्येति आग्निवारुणम्। यद्यपि इदुर्धौ इत्यस्य रूपं तु अस्माभिः किं साधनीयं वर्तते? आग्निवारुणम् इति साधनीयं वर्तते। परन्तु तत्र अग्निश्च वरुणश्च इत्यत्र अग्नि इति शब्दस्य यः ह्रस्व इकारः अस्ति तस्य स्थाने ईत्वविधानम् अस्माभिः यत् पूर्वं सूत्रं पठितम् ईदग्नेः सोमवरुणयोः इत्यनेन भवति। अतः किं लभ्यते? अग्निवरुणौ इति दीर्घ ईकारयुक्तः युक्तं पदं लभ्यते। अग्निवर्णौ देवते अस्य कर्मणः तत्कर्म आग्निवारुणं कर्म भवति। तदेव कथयति अग्रे। आग्निवारुणम् इति सास्य देवता इत्यण इति भवति। अत्रापि पूर्वदेव देवताद्वन्द्वे च इत्यनेन आदिवृद्धिः भवति। नाम एतावत्पर्यन्तं व्याख्याता एतावत्पर्यन्तम् उभयोः एतावत्पर्यन्तमेव स्थितिं प्रदर्शितवान् अस्ति। नाम पूर्वमपि अग्निं यद्यपि मया प्राक्तनस्य प्रयोगस्य सिद्धिः उक्ता पूर्णतया, अत्र एतस्यापि सिद्धिः तथैव वर्तते। नाम वृद्धिविधानम् उक्तं पूर्वमेव, व्याख्यात्रा इदानीम् उच्यमानं वर्तते। वस्तुतः वयं कस्यां स्थितौ स्मः? उभयत्रापि व्याख्यानुसारं तत्र अग्निमरुत् अण अपि च अग्निवरुण अण। प्रथमे उदाहरणे अग्नामरुत् अण, द्वितीय उदाहरणे अग्निवरुण अण इत्यवस्थायां स्मः। तत्र कथयति अग्रे किं? ननु तद्धितेषु चामादेः इत्यादेः अचः इति आदेः अचः वृद्धिविधानात् कथम् उत्तरपदस्य वृद्धिः स्यात्? अणिपरतः तद्धितेषु चामादेः इत्यनेन खलु वृद्धिः विधीयते। तर्हि तु अत्र अग्नामरुत् इत्यत्र तत्र
आद्यस्य एव अकारस्य वृद्धिः स्यात्, मरुत् इत्यस्य मकारोत्तरवर्ति अकारस्य न स्यात्। एवमेव अग्नि वरुण इत्यत्रापि आद्यस्य एव अकारस्य वृद्धिः स्यात्, वरुण इत्यत्र वकारोत्तरवर्ति अकारस्य वृद्धिः न स्यात्। केन? तद्धितेषु चामादेः इत्यनेन। अतः कथम उत्तरपदवृद्धिः इत्यत आह किम आह देवता द्वन्द्वे च इति उभयपदवृद्धिरिति। देवता द्वन्द्वे च इत्यनेन प्रकृतयोः द्वयोः अपि उदाहरणयोः उभयपदवृद्धिः भवति। अग्नामरुत् इत्यत्र अग्नि इति पूर्वपदं यद् वर्तते तस्य अकारस्यापि वृद्धिः भवति, मरुत् इत्यत्र विद्यमानस्य मकारोत्तरवर्ति अकारस्यापि वृद्धिः भवति। एवञ्च अग्नामारुत इति लभ्यते। एवमेव अग्नावारुण इत्यत्रापि अग्निवारुण इत्यत्रापि तत्र अग्नि इति पूर्वपदस्य अकारस्यापि वृद्धिः भवति, उत्तरपदं यद् वर्तते वरुण इति तस्य अपि वकारोत्तरवर्ति अकारस्य तत्रापि वृद्धिः भवति। यथा आग्निवारुण तत्र आग्ना वारुण आग्नि वारुण। प्रथमे उदाहरणे आग्ना मारुत, द्वितीय उदाहरणे च का स्थितिः लभ्यते? आग्नि वारुण इत्यवस्थायाम् इदुवृद्धौ इत्यनेन इत्तु विधानेन पुनः तत्र ह्रस्व इकारः एव लभ्यते। आग्नावारुण आग्ना मारुत इत्यत्र आकारः न श्रूयते, आग्नि आग्ना इत्यत्र नकारोत्तरवर्ति आकारः न श्रूयते, अपि तु ह्रस्व इकारः एव श्रूयते इदुवृद्धौ इति विधानसामर्थ्यात्। एवञ्च आग्निवारुण इत्यत्र दीर्घ ईकारः न श्रूयते, ह्रस्व इकारः एव श्रूयते इदुवृद्धौ इति विधानसामर्थ्यात्। समीचीनम् इति एतावान् विषयः ज्ञातः। अग्रे अत्र कश्चन विचारः। ननु अग्नेः इकारस्य इकारविधिर्व्यर्थः इत्यत आह इदुवृद्धौ। तत्र वृद्धिमति उत्तरपदे अग्नेः इदादेशः स्यात् देवता द्वन्द्वे इत्युच्यते। अग्निशब्दे तु आदौ एव इकारः अस्ति, तस्य स्थानस्य इकारः कुतः इत्येत् अस्माभिः तत्र किञ्चित् दृष्टमपि। नाम आनङ् भवति, पुनः ईदग्नेः सोमवर्णयोः इत्यनेन अपरस्मिन् उदाहरणे दीर्घः भवति, सः आनङ् स च दीर्घः नापेक्षितः, अतः अत्र इदुविधानं क्रियते। सत्यं तदेव अस्ति, परन्तु अत्र इतोपि कश्चन विशेषः अस्माभिः ज्ञातव्यः वर्तते। एवं खलु? इकारस्य इकारविधिर्व्यर्थः इत्यत आह किम् आह आनङम् ईत्वञ्च बाधित्वा इति उपरि कथयति। अलौकिके विग्रहवाक्ये आनङम् ईत्वञ्च बाधित्वा इत् अग्रे कथयति। आग्निमारुतम् इत्यत्र आनङः, आग्निवारुणम् इत्यत्र ईत्वस्य च बाधनार्थम् अग्नेः इकारस्य, तत्र लेखनदोषवशात् इकोरस्य जातमस्ति वा इति मया दृश्यते, तत् कट् कर्तव्यम्। अग्नेः इकारस्य इति कर्तव्यम्। समीचीनम्। पुनः पठामि। अग्निमारुतम् इत्यत्र आनङः, अत्रापि लेखनदोषवशात् अग्नि वा उपरि रेफद्वयमिव दृश्यते, तदपि कट् कुर्वन्तु। लेखनदोषः आग्निवारुण इत्येव अस्ति। यदि भवतां पाठे तथा अस्ति, यदि नास्ति तर्हि तु क्लेशो नास्ति। आग्निमारुतमित्यत्र आनङः अग्निवारुणम् इत्यत्र ईत्वस्य च बाधनार्थम् अग्नेः इकारस्य पुनः इकारविधानम् इत्यर्थः। समीचीनम्। एषः विषयः ज्ञातः अस्माभिः, रूपसिद्धिः अपि कृता वर्तते, सत्यम्। परन्तु तत्र पुनः आपत्तिः प्रकट्यते। ननु समर्थानां प्रथमाद्वा इत्यत्र परिनिष्ठितात् तद्धितोत्पत्तिः इति वक्ष्यते, मूले एव वक्ष्यते तद्धितप्रकरणेषु। नाम तत्र परिनिष्ठितात् कृतसन्धिकार्यात् इत्यर्थः। कृतसन्ध्यादिकार्यादेव तत्र तद्धितोत्पत्तिः भवति।
नाम अण यदि कर्तव्यः तर्हि ततः तस्य अण इति नाम तद्धित प्रत्ययः यदि कर्तव्यः तर्हि तद्धित प्रत्ययात् पूर्वं तस्य शब्दस्य निर्माणार्थं या कापि प्रक्रिया वर्तते सन्धितः आरभ्य अथवा यत्किमपि विधानं वर्तते वृद्धिविधानं वा गुणविधानं वा तत्सर्वम् आदौ सम्पन्नं भवतु ततः परम् एव तत्र तद्धितोत्पत्तिः भवति। तर्हि प्रकृते अपि अण इति प्रत्ययः तद्धित प्रत्ययः अत्र सास्य देवता इत्यस्मिन् अर्थे यदि कर्तव्यः तर्हि आदौ आनङ् भवतु क्व तत्र अग्नामारुतौ इत्यत्र अपि च आदौ ईत् भवतु क्व अग्नी वरुणौ इत्यत्र कृत आनङः कृत इदादेशाद् एव च कृतानङादेशात् कृता इदादेशाद् एव तत्र तद्धितोत्पत्तिः भवितुम् अर्हति। समीचीनम्। ततः पूर्वं तद्धितोत्पत्तिः न भवति। कुतः? परिनिष्ठितादेव किमुक्तं परिनिष्ठितादेव तद्धितोत्पत्तिः भवति इति। नाम तस्मिन् शब्दे यत्किमपि कार्यं यत्किमपि विधानं नावशिष्टं स्यात् कर्तुं यत् तद्धितोत्पत्तेः परं भवेत्। आदौ एव तस्य तत्शब्द सम्बन्धि सर्वमपि कार्यं सम्पन्नं भवेत् इति। ततः परमेव तस्मात् तद्धितोत्पत्तिः भवति इति समर्थानां प्रथमाद्वा इत्यत्र विस्तरेण वयं पठिष्यामः। परन्तु सद्यः अत्र भवन्तः तत्रत्यं विषयं लाघवेन अवगन्तुं प्रयत्नं कुर्वन्तु। किमर्थं तथा परिनिष्ठितात् एव तद्धितोत्पत्तिः भवति इत्यत्र सन्ति प्रयोजनानि, बहूनि प्रयोजनानि सन्ति, परन्तु अग्रे वक्ष्यन्ते। तर्हि अत्र अपि यदि तद्धित प्रत्ययः अण इति कर्तव्यः ततः पूर्वं यः शब्दः वर्तते यस्मात् अण विधीयमानः वर्तते तस्य पूर्णतया परिनिष्ठितत्वं भवेत्। नाम तत्र सन्धिकार्यादिकम् अथवा वृद्ध्यादिकार्यादिकम् अथवा यत्किमपि तत्र केनचन आगमनेन भाव्यं केनचित् आदेशेन भाव्यं तत्सर्वमपि सम्पन्नं भवतु। ततः परमेव तद्धित प्रत्ययः भवति। एवञ्च अग्नामरुतौ अग्निवर्णौ इत्यनयोः परिनिष्ठितत्वं तदैव सम्भवति यदि अत्र आदौ आनङादेशः अपि च ईदादेशः कृतः भवति अग्निशब्दस्य इकारस्य। ततः परमेव तद्धितोत्पत्तिः भवितुम् अर्हति इति समर्थानां प्रथमाद्वा इत्यत्र वक्ष्यते। तथा सति किं स्यात् इति अग्रे उच्यमानं वर्तते। तथा च अग्नामरुतौ देवते अस्य इति अग्निवरुणौ देवते अस्य इति विग्रहे अग्नामरुच्छब्दात् अग्निवरुणशब्दाच्च आनङ ईत्वाभ्यां परिनिष्ठितात् देवताद्वन्द्वात् सास्य देवता इत्यण तद्धितः उत्पद्यते। अग्नामरुत इत्यस्मात् शब्दात् अग्नामरुत एतस्मात् शब्दात् अग्निवरुण इति एतस्मात् शब्दाच्च तत्र तद्धितस्य उत्पत्तिः भवति। परिनिष्ठितादेव तद्धितोत्पत्तिः भवति इति समर्थानां प्रथमाद्वा इति सिद्धान्तवशात्। परिनिष्ठितत्वं च कदा? आनङः विधानात् परमेव अथवा ईदादेशविधानात् परमेव। समीचीनम्। कथयति ततः तन्निमित्तक उभयपदवृद्धिः। समीचीनम्। उभयपदवृद्धिः भविष्यति यथा अस्माभिः कृता एव देवताद्वन्द्वे च। कथयति ततः इदवृद्धौ इत्यस्य प्रवृत्तिः इति क्रमः। ततः परम् इदवृद्धौ इत्यस्य प्रवृत्तिः भविष्यति इति प्रक्रमः अत्र वर्तते। समीचीनम्। कथयति ततश्च तद्धितोत्पत्तेः प्रागेव तद्धितोत्पत्तेः पूर्वमेव प्रवृत्तयोः आनङ ईत्वयोः कथम् इदवृद्धौ इत्यनेन बाधः। नाम यः आनङ वर्तते यच्च ईत्वं वर्तते तयोः इदवृद्धौ इत्यनेन बाधः भवति। तयोः प्राप्तौ सत्याम्
इत्त्वं तत्र अग्निशब्दस्य विधीयते तत् कथं युज्यते इति पृच्छ्यते। कुतः किमर्थं न युज्यते, का तत्र आपत्तिः चेत् तद् कथयति अग्रे। युगपत् प्रवृत्तावेव बाध्यबाधक भावाभ्युपगमात्। युगपत् प्रवृत्तौ एव बाध्यबाधकत्वं भवति खलु। आनङादेशः ईदादेशः अपि च इत्त्वविधानम्। आनङादेशः इत्त्वविधानम् क्व अग्ना मारुत इत्यत्र आग्निमारुतम् इत्यत्र आनङादेशः इत्त्वविधानम् अपि च ईदादेशः इत्त्वविधानम् क्व आग्निवारणम् इत्यादिषु। एतत् उभयम् अपि यदि युगपत् प्रवृत्तं स्यात्, एकस्मिन्नेव समये प्रवृत्तं स्यात्, तदा तत्र बाध्यबाधकभावः उच्यते खलु। प्रकृते तु पूर्वमेव आनङादेशस्य अथवा ईदादेशस्य प्रवृत्तिः भवति, ततः परम् उभयपद्वृद्धिविधानानन्तरं तत्र वृद्धौ उभयपदवृद्धिविधानानन्तरं ततः तत्र तद्धितप्रत्ययः उत्पद्यते। समीचीनम्। तत्र क्षन्तव्यः, उभयपदवृद्धिविधानानन्तरं तद्धितप्रत्ययः उत्पद्यते, परन्तु तत्र अणिसति उभयपदवृद्धिः जायते। समीचीनम्। अणिसति उभयपदवृद्धौ सत्यां तत्र उत्तरपदे परतः, नाम वृद्धिमति उत्तरपदे परतः इदविधानं भवति। तर्हि इदविधानं च अग्निशब्दस्य एव उक्तं वर्तते, न तु अग्नाशब्दस्य उक्तं, नैव च अग्निशब्दस्य उक्तम्। अग्नि इति ह्रस्व इकारस्य एव तत्र इदविधानम् उक्तम् उच्यमानं वर्तते। परन्तु प्रकृते तु इदम् इदविधानम् आनङः अपि च ईदादेशस्य बाधकं न भवति खलु। कुतः? यतः युगपत् एकस्मिन्नेव काले उभयोः प्रवृत्तिः नास्ति। समीचीनम्। अतः प्रकृते बाध्यबाधकभावः एव नोत्पद्यते। कथं तर्हि इदवृद्धौ इत्यनेन तत्र आनङादेशस्य अथवा ईदादेशस्य बाधः स्यात्। उक्तञ्च भाष्ये किं कथयति? उक्तञ्च भाष्ये भुक्तवन्तं प्रति मा भुङ्क्ताः इत्युक्ते किं तेन कृतं स्यात् इति। न भुक्तवन्तं प्रति मा भुक्ताः इति यदि उच्यते, नाम यः भुक्तवान् भवति तस्य कृते यदि उच्यते किं मा भुङ्क्ताः इति, नाम मा खाद इति, किं तेन कृतं स्यात्, तर्हि तादृशवचनेन किं, तादृशवचनस्य किं प्रयोजनम् इति। आदौ एव यः भुक्तवान् अस्ति, यः न भुक्तवान् अस्ति तस्य कृते यदि उच्येत तर्हि तु तादृशवचनेन प्रयोजनम् अस्ति। यः आदौ एव खादितवान् अस्ति तर्हि पुनः खादेत् इति कथम् इति भाष्यस्य निदर्शनमत्र दीयते। अतः आह, नाम एतादृश बाध्यबाधकप्राप्तेः अभावे सति आह, किम् आह, अलौकिकविग्रहवाक्ये इति मूले पश्यन्तु। अलौकिकविग्रहवाक्ये आनङम् ईत्वं च बाधित्वा ईत् इति भवति। नाम अत्र अलौकिकविग्रहवाक्यं यदा वयं कुर्मः तस्मिन् समये एव तत्र आनङः अपि च इत्वस्य बाधं कृत्वा तत्र इदुविधानम् अग्निशब्दस्य मन्तव्यम्। किं कथयति अग्रे? अग्निमरुत औ देवते अस्य, अग्निवरुण औ देवते अस्य च तद्धित अलौकिक विग्रह वाक्ये इति तद्धित अलौकिक विग्रह वाक्ये आनङ ईत्वे प्रवर्तमाने बाधित्वा इदविधिः प्रवर्तते इत्यर्थः। तत्रैव तत्र अलौकिक विग्रह वाक्ये एव आनङः बाधः अथवा ईदादेशस्य बाधः।
एवं खलु तत्र वस्तुतः अग्नि मरुत औ देवते अस्य इति क्षन्तव्य एतत्तु लौकिकविग्रहत्वं भजते खलु तद् न अलौकिकविग्रहत्वमेव कथयन् अस्ति किम् मरुत औ देवते यस्य इति अग्निवरुण औ देवते अस्य इति च तद्धित अलौकिकविग्रहवाक्य नाम तद्धित अलौकिकविग्रहवाक्यत्वम् एतेन अत्र उक्तम् वस्तुतः एतद् अलौकिकविग्रहः अयम् अलौकिकविग्रहः सम्यक् न कृतः अलौकिकविग्रहस्तु तत्र अग्निमरुत औ अण् इति कर्तव्यः सास्य देवता इत्यस्मिन् अर्थे विद्यमानः प्रत्ययः अण् इति ग्राह्यः यथा मया पूर्वमपि उक्तमासीत् एवं खलु इति मम भाति यतः देवते अस्य इति तु लोके व्यवह्रियते एव भोः लोके प्रत्ययः न विधीयते अतः प्रत्ययाभावात् अतः लोके प्रत्यय प्रयोगाभावात् अत्र तद्धित परकः प्रत्ययः प्रयोक्तव्यः समीचीनम् अतः अलौकिक विग्रह अत्र एवं प्रदर्शनीयः अग्निमरुत औ अण अग्निवरुण औ अण इति वक्तव्यम् लौकिक विग्रहस्तु भविष्यति एवं अग्निमरुतौ देवते अस्य इति लौकिक विग्रहः भविष्यति अतः एतद् मिश्रितं किञ्चित् गडबड अस्ति इति मम भाति अत्र अग्निमरुत औ अण इति वक्तव्यम् अग्निवरुण औ अण इति अलौकिक विग्रह प्रदर्शनीयः तत्र अतः तादृशं विग्रहं मनसि कृत्वा भवन्तः अत्र चिन्तनं कुर्वन्तु इति मम निवेदनम् यतः अन्यथा असिद्धान्तः प्रसरेत् इति भवतु नाम इति अलौकिक विग्रहवाक्ये आनङ् इत्वे प्रवर्तमाने बाधित्वा इद्विधिः प्रवर्तते इत्यर्थः अलौकिक विग्रहवाक्ये एव तत्र बाध्यबाधकभावः आनङ्गे आनङः इत्वस्य च अथवा इत्वस्य च मितः कर्तव्यः अलौकिक विग्रहवाक्ये समये एव तत्र आनङः अपि च इत्वस्य निवृत्तिः इदादेशविधानसामर्थ्यात् कर्तव्या इति पुनः कथयति किम् यद्यपि तदानीम् उत्तरपदस्य वृद्धिमत्वं नास्ति पुनः समस्या अस्ति उत्तरपदं वृद्धिमति एव तत्र इदविधानम् उक्तं तर्हि वृद्धिमत् अलौकिकविग्रहवाक्यवेलायां तु तत्र उत्तरपदस्य वृद्धिमत्वमेव नास्ति मरुत इत्यस्य कथयति तद्धिताभावात् नाम तद्धितप्रत्ययस्य अभावः नाम तद्धितप्रत्ययः एतावता न कृतः इति तर्हि अलौकिकविग्रहवाक्ये यथा एतेन स्वीकृतः तथैव स्वीकर्तव्यं वा इति किम् अग्निमरुत औ देवते अस्य इति अग्निवरुण औ देवते अस्य इति अलौकिकविग्रहः स्वीकृतश्चेत् तर्हि तत्र तद्धिताभावः नाम तद्धितसंज्ञकः प्रत्ययः न भवति इति कथयति तथापि उत्तरपदस्य भाव्येन वृद्धिमत्वम् इह विवक्षितम् इति भावः नाम उत्तरपदस्य भाव्या इव भाव्येव इति कथयति खलु भाव्येव वा भाव्या एव वा इति वक्तव्यं वा अस्तु तथापि उत्तरपदस्य भाव्या इव वृद्धिमत्वम् इह विवक्षितम्
अथवा भाव्या एव इति कर्तव्यं वा इति मम भाति, भाव्यैव इति वक्तव्यं वा इति मे भाति। उत्तरपदस्य भाव्या एव वृद्धिमत्वम् इह विवक्षितम् इति भावः। कथं कथम् अन्वयः कथं वाक्ये पश्यन्तु। तथापि उत्तरपदस्य भाव्या एव वा इव वा, भाव्या इति चेत् वृद्धिमत्वम् इत्यनेन सह अन्वयः कथम्, अभिप्रायः एषः। उत्तरपदस्य वृद्धि भाव्या नाम भविष्यति, अत्र करिष्यते, या अत्र भाव्या वृद्धिः वर्तते तदेव अत्र वृद्धिमत्वं, वृद्धौ इत्यनेन वृद्धिमत्वं यः अर्थः स्वीकृतः तेन वृद्धिमत्वेन विवक्ष्यते इत्यर्थः। समीचीनम्। सन्ति अत्र विचाराः केचन। अधिक व्याख्या प्रपञ्चे यदि न पठनीयं तर्हि तत्र मूलस्य स्पष्टतां कुर्वन्तु। किम् उक्तम्? अलौकिके विग्रहवाक्ये आनङ्गयित्वं च बाधित्वा अत्र इत विधानं भवति। एतावत्पर्यन्तं तु अवश्यम् अवगच्छन्तु यदत्र बाध्यबाधकभावः नास्ति इति कृत्वा तत्र अलौकिकविग्रहवाक्ये एव आनङम् अपि च ईत्वं बाधित्वा इदविधानस्य विधानं कर्तव्यम्। परिनिष्ठितात् यदि नाम कृदानङादेशात् अथवा कृदेदादेशात् कृत इदादेशात् यदि तत्र वयं इदविधानं कर्तुं गच्छामः तर्हि तत्र बाध्यबाधकभावः न प्रवर्तते। आनङि आनङः इतश्च, आनङः इदविधानस्य च अथवा ईदादेशस्य इदविधानस्य च इति। कुतः एषा सर्वापि व्याख्या अथवा अयं सर्वोपि इदं सर्वमपि विधानं कुतः चेत् इदादेशः यः अस्ति सः अग्निशब्दस्य उक्तः वर्तते। एवं खलु? न तु आनङादेशात् परं यः अग्ना इति शब्दः लभ्यते अथवा ईदादेशात् परं यः अग्नि इति शब्दः लभ्यते तस्य ईदादेशः नोक्तः। सूत्रेण अग्निशब्दस्य एव तत्र ईदग्नेः सोमवर्णयोः ततः अग्निः इति अग्नेः इति अनुवर्तते, अतः अग्निशब्दस्य एव अयमादेशः उक्तः भवति। अतः आनङादेशात् परम् अथवा तत्र ईदादेशात् परं तु तत्र ह्रस्वः अग्निशब्दः इकारान्तः न लभ्यते खलु। तथा चेत् इदादेशस्य प्रवृत्तिः एव न स्यात्। कुतः? अग्निशब्दस्य एव इदादेशः उक्तः वर्तते। तर्हि किं कर्तव्यं? तर्हि तत्र एवं कर्तव्यम्, अलौकिकविग्रहवाक्यवेलायाम् एव तत्र इदादेशः वक्तव्यः, नाम आनङं प्रबाध्य इदादेशः वक्तव्यः। अलौकिकविग्रहवेलायां तु अग्निशब्दः लभ्यते एव। यथा अग्नि औ देवते अस्य, अग्नि औ अग्निवरुण देवते अस्य, तत्र तु अग्निशब्दः लभ्यते एव। अतः तस्य इदादेशः वक्तव्यः। अग्निमरुत् इत्यत्र प्राप्तम् आनङं प्रबाध्य इदादेशः, अग्निवरुण औ इत्यत्र प्राप्तम् इदादेशं प्रबाध्य इकारादेशः। समीचीनम्। तर्हि तत्र वृद्धिमत् पदम् अग्रे नास्ति इति शङ्का जायते। यथा वृद्धिमति परतः एव तत्र वृद्धिः भवति इति शङ्का जायते, तस्य निरासस्तु तत्र उक्तः। नाम अत्र उत्तरपदस्य यदा वृद्धिः भाव्या नाम भविष्यति इति प्रसङ्गे सति इति अर्थः वस्तुतः सूत्रस्य आहत्य ग्राह्यः। वृद्धिमति उत्तरपदे नाम वृद्धिमत्वम् अस्य उत्तरपदस्य सम्पत्स्यते अणिपरतः तादृश अग्निशब्दस्य इदादेशः अलौकिकविग्रहवेलायाम् एव कर्तव्यः इति आहत्य सूत्रस्य अर्थः अस्माभिः ज्ञातव्यः। समीचीनम्। अपि च अलौकिकविग्रह तद्धितेषु अग्नि औ देवते अस्य इति वा अग्निमरुत् औ देवते अस्य इत्यादि वा अथवा अग्निमरुत् औ
अण इत्यादि वा एवं रीत्या लौकिक विग्रह कर्तव्यः वा तत्तु तद्धित प्रकरणे अस्माकं स्फुटता सा स्फुटता तद्धितेषु भविष्यति। यावत् अहं चिन्तयामि तत्र अणम् आदाय एव प्रत्ययम् आदाय एव तत्र अलौकिक विग्रहं वयं कुर्मः। वस्तुतः अग्निमरुत औ देवते अस्य इति अलौकिक विग्रहः न युज्यते। अतः तत्र अयं च यः पक्षः उपस्थापितः अस्ति एतेन व्याख्यात्रा यद्यपि तदानीम् उत्तरपदस्य वृद्धिमत्वमेव नास्ति इति तद्धिताभावात् तथापि उत्तरपदस्य भाव्या वृद्धिमत्वम् इह विवक्षितम् इति यः पक्षः उपस्थापितः इत्यत्र किञ्चित् विचारणीयम् अस्ति। यतोहि अलौकिकविग्रहः यः प्रदर्शितः एतेन सः अलौकिकविग्रहः न मम युक्तः इति भाति। तथापि अलौकिकविग्रहपरिपाटी एकवारं तत्र तद्धितेषु एव अस्माभिः स्फुटीकर्तुं शक्यते। तत्र उदाहरणाय किमपि पश्यामः एकम् तद्धितस्य आरम्भे एव पश्यामः तस्यापत्यम् औपगवः इति उदाहरणं साध्यते खलु। पश्यतु तत्र कथयति औपगवः इति कश्चन प्रयोगः अस्ति। अधुनैव स्पष्टतां कुर्मः। उपगोः अपत्यम् औपगवः तत्र उपगोः अपत्यं पुमान् इति लौकिकविग्रहः स्थाप्यते। अलौकिकविग्रहः भवति उपगुङस् यह षष्ठ्यंत समर्थ प्रातिपदिक वाला अलौकिक विग्रह है। तस्यापत्यम से अण प्रत्यय हुआ। अस्तु तर्हि अलौकिक विग्रह तत्र प्रत्यय युक्तः एव अलौकिक विग्रहः स्वीक्रियते। उससे अण प्रत्यय हुआ। उस अण्णन्त की होती है प्रातिपदिक संज्ञा। किससे? तद्धितेषु चामादेः सत्यं सत्यं सम्यगेव उक्तमेतेन नास्ति दोषः अस्माकमेव अवगमने तत्र अस्ति काचित् न्यूनता। वस्तुतः अलौकिक विग्रह अत्र अयमेव अग्निमरुत औ तावदेव। देवते अस्य इति तु स्पष्टतार्थम् उक्तवान् अस्ति तावदेव। अणसहितस्य अलौकिक विग्रह विधानम् इति नास्ति वस्तुतः। अणसहितस्य तु प्रातिपदिक संज्ञा भवति केन कृत्तद्धित समासाश्च इत्यनेन। समीचीनं। तर्हि व्याख्यात्रा उक्तः विचारः विचिन्त्य एव उक्तः अस्ति। अस्माकमेव तत्र अवगमने काचित् न्यूनता यदि अस्ति तर्हि तद्धित प्रकरणे सा न्यूनता स्पष्टता यास्यति। भवतु नाम तर्हि एतावान् विषयः अत्र अस्माभिः ज्ञातः पठितः। इतः परं वयम् अत्र सूत्रे पठितम् एकं विचारं शृणुमः। विचारः नाम अग्रे वार्तिकम् अस्ति, निषेधविधायकं वार्तिकम् अस्ति। यत्कार्यम् इद्वृद्धौ इत्यनेन कृतं तस्य कार्यस्य इद्वृद्धौ इत्यनेन किं कृतम्? इदादेशः कृतः, इकारादेशः कृतः। कस्य? अग्निशब्दस्य। तस्य अग्निशब्दस्य इकारादेशः क्वचिन्नापि अपेक्षितः। अतः तदर्थं वार्तिकम् आरभ्यते। किम्? विष्णुना इति नैव नैव ततः पूर्वम् अस्माभिः प्रत्युदाहरणानि तु चिन्तितानि एव खलु। अस्तु विष्णुना इति वार्तिकम् अनन्तरं पश्यामः। अदु प्रत्युदाहरणं चिन्तयामः। प्रत्युदाहरणम् अस्ति, पश्यन्तु। वृद्धौ किम् इति नाम वृद्धौ इति नोच्येत इत् एतावदेव यदि सूत्रं क्रियेत तर्हि का पत्तिः? तर्हि तत्र उच्यते आग्नेन्द्रः इत्यत्रापि यत्र वृद्धि शब्दविधायकं पदं परतः नास्ति अथवा वृद्धिमत् पदं यत्र परतः नास्ति तत्रापि अग्निशब्दस्य इत्वं भविष्यति। तत्तु नापेक्षितम्। समीचीनम्। आग्नेन्द्रः इत्यत्र पश्यन्तु व्यवस्थां कथयति अग्रे किम्? अग्निश्च इन्द्रश्च अग्नेन्द्रौ। कथं? देवता द्वन्द्वे च इत्यनेन आनङ्
अग्निशब्दात् इन्द्र इति शब्दे परे देवताद्वन्द्वे च इत्यनेन आनङ् विधीयते। अथ अग्निशब्दे यः इकारः तस्य स्थाने आकारः भवति अग्ना इन्द्र इति लभ्यते। ततः कथयति अग्रे आद्गुणः इत्यनेन सूत्रेण गुणः भवति। अतः अग्नेन्द्र इति लभ्यते। अग्रे अग्नेन्द्रौ देवते अस्य इति आग्नेन्द्रः। अग्नौ देवते अस्य इत्यवस्थायां सास्य देवता इत्यनेन अण एवं खलु। अतः अग्नेन्द्र अण। ततः प्रकृते आदिवृद्धिः भवति। अग्नेन्द्र इत्यत्र विद्यमानस्य यः अकारः वर्तते अग्नि इति शब्दस्य तस्य स्थाने आदिवृद्धिः भवति एवं खलु। अतः आग्नेन्द्र इति सिद्धं भवति। कथयति अग्रे अत्र इन्द्रशब्दस्य उत्तरपदस्य वृद्धिमत्वाभावात् इद्वृद्धौ इति नेति भावः। समीचीनम्। अत्र उत्तरपदं किं वर्तते इन्द्र इति वर्तते। तस्य तु वृद्धिमत्वमेव नास्ति। वृद्धिमत्वमेव नास्ति यदि तर्हि इद्वृद्धौ इत्यनेन आनङं प्रबाध्य इत्वमपि न भवति। यदि अत्रापि इत्वं स्यात् तर्हि अग्नि इन्द्र अग्नीन्द्र आग्नि इन्द्र आग्नीन्द्र इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः आग्नेन्द्रः इति। अतः इद्वृद्धौ इति न भवति इति। अग्रे कथयति देवताद्वन्द्वे च इति उभयपदवृद्धिमाशङ्क्याः। किं भोः यथा तत्र आग्निमारुतम् इत्यत्र आग्निवारुणम् इत्यत्र उभयपदवृद्धिः कृता देवताद्वन्द्वे च तद्वत् अत्रापि उभयपदवृद्धिः भवितुमर्हति खलु। इन्द्रशब्दे विद्यमानः यः इकारः तस्य स्थाने अपि वृद्धिः क्रियताम् ऐन्द्र इति क्रियताम्। ततः परं वृद्धिमत्वम् अग्रे लप्स्यते एव। ततः अग्नि आग्नेन्द्र इत्यत्र आनङं प्रबाध्य इदादेशः क्रियताम्। तर्हि स्थितिः भविष्यति आग्नि ऐन्द्र इति स्थितिः स्यात्। तथा यण् कर्तव्यः स्यात् आग्न्य ऐन्द्र आज्ञैन्द्र आज्ञैन्द्र इति अनिष्टः प्रयोगः स्यात्। परन्तु सः अनिष्टः प्रयोगः यथा न स्यात् तदर्थं प्रकृते उत्तरपदस्य इन्द्र इति शब्दस्य आदिवृद्धिः वारणीया खलु। इन्द्र इति शब्दस्य इकारस्य वृद्धिः वारणीया खलु। अतः तदर्थम् उपायं कथयति इति। किं कथयति पश्यन्तु। कथयति देवताद्वन्द्वे च इति उभयपदवृद्धिमाशङ्क्याः नेन्द्रस्य परस्य। पठिष्यते अस्माभिः सूत्रम् इति उत्तरपद वृद्धिप्रतिषेधः। नाम यत्र द्वयोः पदयोः मध्ये यदि उत्तरपदत्वेन इन्द्रशब्दः लब्धः तस्य तत्र उभयपदवृद्धिः न एकस्य एव पदस्य वृद्धिः भवति। उत्तरपदे विद्यमानस्य उत्तरपदत्वेन यदि इन्द्रशब्दः विद्यमानः क्वचित् वर्तते देवताद्वन्द्वे तदा तत्र इन्द्रशब्दस्य वृद्धिः न इन्द्रशब्दस्य इकारस्य वृद्धिः न इति केन उच्यते नेन्द्रस्य परस्य इत्यनेन उच्यते। तत्तु अग्रे पठिष्यते अस्माभिः। समीचीनम्। अतः तत्र वृद्धि परकत्वमेव न लभ्यते इति कृत्वा वृद्धिमत् पदं परतः न लभ्यते इति कृत्वा अत्र इदादेशः अपि आनङं प्रबाध्य न भवति क्व आग्नेन्द्रः इत्यत्र अपितु तत्र इकारस्य आनङ इति आदेशः एव भवति देवताद्वन्द्वे च इत्यनेन। देवताद्वन्द्वे च इति सूत्रद्वयमस्ति इति मया उक्तमेव। अतः भ्रमः मास्तु। समीचीनम्। अतः एवं रीत्या अस्यापि प्रयोगस्य सिद्धिर्जायते। समीचीनम्। अग्रे अस्ति सूत्रम् दिवो द्यावा क्षन्तव्य सूत्रं न ततः पूर्वं वार्तिकम् अवशिष्टमस्ति यदा आरब्धमासीत् अस्माभिः विष्णुना इति। किमुच्यते एतेन वार्तिकेन इत्येत् कथयति विष्णुशब्दे परे अग्नेः इकारो नेति वक्तव्यमित्यर्थः।
किमुदाह्रियते आज्ञा वैष्णवम् कथं विग्रहः अग्निश्च विष्णुश्च अग्ना विष्णु इति विग्रहः क्रियते समीचीनम् तत्र देवता द्वन्द्वे च इत्यनेन आनङ् भवति समीचीनम् का स्थितिः लभ्यते अग्ना विष्णु इति लभ्यते द्वन्द्वे अग्रे अग्ना विष्णु देवते अस्य इत्यर्थे सास्य देवता इत्यनेन अण समीचीनम् तर्हि अत्र अलौकिक विग्रहवेलायाम् आनङं प्रबाध्य इदादेशः प्राप्नोति आग्निमारुतम् आग्निवारुणम् इत्यादिवत् परन्तु सः इदादेशः अत्र नापेक्षितः अत्रापि आनङं प्रबाध्य यदि इदादेशः स्यात् तर्हि आग्निवैष्णवम् हविः इत्यस्य विशेषणमस्ति तर्हि आग्निवैष्णवम् इति अनिष्टः प्रयोगः स्यात् सोनिष्टः प्रयोगः यथा न स्यात् तदर्थं तत्र विष्णुना इत्यनेन इदविधानस्य निषेधः क्रियते इदविधानस्य यदि निषेधः जातः तर्हि आनङं प्रबाध्य सः इदादेशः न प्रवर्तते आनङ् तथैव तिष्ठति अतः आज्ञा वैष्णवं हविः इति तत्र सिद्ध्यति कथयति देवता द्वन्द्वे च इति उभयपदवृद्धिः उभयपदवृद्धिः भवति नाम अग्नि इत्यत्र विद्यमानस्य अकारस्य विष्णु इत्यत्र विद्यमानस्य वकारोत्तरवर्ति इकारस्य अतः वैष्ण इति आयाति आज्ञा वैष्णवम् इति खलु साधनीयम् तर्हि तत्र आज्ञा विष्णु अग्ना विष्णु इति शब्दात् अण् प्रत्ययः भवति उभयपदवृद्धिः भवति का स्थितिः जायते आज्ञा विष्णु आज्ञा वैष्णु अण् ओर्गुणः इत्यनेन विष्णु इत्यत्र विद्यमानस्य उकारस्थाने ओकारादेशः ओ इति गुणवर्णः अतः आज्ञा वैष्णो अ समीचीनम् एचो एवायावः इत्यनेन अवादेशः आज्ञा वैष्ण अव अ आज्ञा वैष्णव सु अम् आज्ञा वैष्णवम् कुतः अमादेशः चेत् तत्र हविः यद्विशेष्यं वर्तते तन्नपुंसकलिङ्गे वर्तते अतः आज्ञा वैष्णवम् इति नपुंसकलिङ्गे तस्य विशेषणमपि तद्धितान्तं व्यवह्रियते इत्यर्थः समीचीनम् अग्रे कथयति इत्वाभावाद् आनङेव इत्वन्न भवति विष्णुना इति निषेधसामर्थ्यात् अतः प्रकृते आनङेव भवति इत्यर्थः समीचीनम् इति एतावान् विषयः अस्मिन् सूत्रे वर्तते अतः प्रकृते तत्र वार्तिके अपि अवधानं कर्तव्यम् इदुविधानसन्दर्भे तु तत्र विशिष्य अस्माभिः कश्चन सैद्धान्तिकः यः विचारः कृतः तत्रापि अस्माभिः निश्चयेन अवधानं कर्तव्यम् नाम बाध्यबाधकभावः आनङ् विधाने अपि च इदु विधाने कथं न भवति नाम परिनिष्ठितात् एव तद्धितप्रत्ययः यदि तद्धितप्रत्ययः भवति इति सिद्धान्तस्वीकारे तत्र आनङि इदादेशे च बाध्यबाधकभावः एव न भवति अतः तत्र अयं सिद्धान्तः प्रतिपाद्यते अलौकिकविग्रहवाक्ये एव तत्र आनङम् इत्वञ्च बाधित्वा इदादेशः वक्तव्यः वस्तुतः सः सिद्धान्तः कथम् आयातः इत्येतत् सूत्रारम्भसामर्थ्यादेव किम् इद्वृद्धौ इति विधानारम्भसामर्थ्यादेव सः सिद्धान्तः उत्पन्नः भवति अन्यथा अग्निशब्दः एव न लभ्यते खलु यस्य इदविधानं कर्तव्यम्
न वा? अतः तत्र बाध्यबाधक भावं विधाय तत्र अग्निशब्दस्य आनङादेशे प्राप्ते सति अथवा इदादेशे प्राप्ते सति तत्र इकारादेश विधान सामर्थ्यात् तयोः बाधः मन्तव्यः इति वस्तुतः इदविधानेनैव तादृशः सिद्धान्तः अस्माकं पुरतः आयाति। भवतु अत्र चिन्तनं कुर्वन्तु। कश्चन संशयः यदि स्यात् भवन्तः समूहादिषु मां प्रष्टुं शक्नुवन्ति। पुनरपि तत्र व्याख्यातुम् अथवा स्पष्टीकर्तुं सिद्धाः वयम्। पुनः पुनः पठ्यते चेत् अत्रैव सिद्धता स्पष्टता भवति इत्यत्र संशयः नास्ति इति। एतावान् अस्माकम् अद्यतनपाठः अपि समाप्तिं याति। षोडशः अयं पाठः सम्पन्नः। अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।